श्री आदित्य कवचम्। अस्य श्री आदित्य कवच स्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रृङ्बीजं ऋणं शक्तिः सुङ्कीलकं मम आदित्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं जपा कुसुम संकाशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा। अथ कवचं गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सख्थनी पुरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्य कवच स्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रृङ्बीजं ऋणं शक्तिः सुङ्कीलकं मम आदित्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं जपा कुसुम संकाशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा। अथ कवचं गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सख्थनी पुरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं
पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रृङ्बीजं ऋणं शक्तिः सुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा। अथ कवचं घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सप्तनी पुरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मातिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रृङ्बीजं ऋणं शक्तिः सुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा। अथ कवचं घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सप्तनी पुरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मातिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य
अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं ऋणं शक्तिः सुंकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा अथ कवचं गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कंठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सप्तनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मातिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं ऋणं शक्तिः सुंकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा अथ कवचं गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कंठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सप्तनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मातिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं
ऋणं शक्तिः सुंकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा अथ कवचं गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कंठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्थनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं ऋणं शक्तिः सुंकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा अथ कवचं गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कंठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्थनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंघे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं ऋणं शक्तिः सुंकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं
जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा अथ कवचं गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्थनि उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मातिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं ऋणं शक्तिः सुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा अथ कवचं गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्थनि उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मातिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं ऋणं शक्तिः सुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूरालम्बमाल्यं च रक्तगन्धानुलेपनं
माणिक्यरत्नखचित् सर्वाभरणभूषितं सप्तास्वररथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं गृणिभिः परिसेवितं ध्यायेत् पठे सुवर्णाभं सूर्यस्य कवचं मुदा अथ कवचं घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कंठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजो पातु प्रभाकरः करावबजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्थनि पुरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्तण्डो गुल्फो पातु त्वविशाम्पति पादो दिनमणिः पातु पातु मित्रो अखिलं वपुः आदित्यकवचं पुण्यं भेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय सन्नक्तचूर्णं सुवर्णतोयं सुकुसुमाभं सुकुशं सुपुष्पं पदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद इति श्री आदित्यकवचं सम्पूर्णम्।